श्रीगुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 17-20। 17 मधुरस्मितेन रमते मां सलकुचभारमन्दगमनेन मध्ये काञ्चि मनो मे मनसिज साम्राज्यगर्वबीजेन। 18 धरणिमयीं तरणिमयीं पवनमयीं गगनदहन होतृमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पम् आदिमामीक्षे। 19 लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्य दुपकम्पं पीनस्थनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम्। 20 श्वेतामन्तरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाथे स्फीता कुचसीम्नि शाश्वती माता। मधुरस्मितेन रमते मां सलकुचभारमन्दगमनेन मध्ये काञ्चि मनो मे मनसिज साम्राज्यगर्वबीजेन। धरणिमयीं तरणिमयीं पवनमयीं गगनदहन होतृमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पम् आदिमामीक्षे। लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्य दुपकम्पं पीनस्थनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम्। श्वेतामन्तरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाथे स्फीता कुचसीम्नि शाश्वती माता।